Yeah.
वाजिने च नमो भर्मिणे च मरुदिने च नमः शुकाय सुसेनाय च नमो दुर्ग्याय च आनन्द्याय च नमो शुकाय च नमो निखण्डिने च बुद्धिमते च नमो तीक्ष्णे कवेजाय दिने च नमः स्वायुकाय स्वन्मये च नमः स्त्याय दुर्ग्याय च नमः काट्याय च नित्याय च नमः बुल्याय च सजाय च नमो नारेयाय च वैशन्ताय च नमः भूप्याय च अव्याय च नमो विद्याय च अव्याय च नमो वेद्याय च अव्याय च नमो वज्ञाय च अव्याय च नमो वाक्याय च विज्ञाय च नमो वासुयाय च वासुदाय च नमः सोमाय चन्द्राय च नमः स्थाम्राय च अरुणाय च नमः शङ्खवे च वसुपदये च नमः मृणाय च भीमाय च नमो प्रेवताय च दूरे वदाय च नमो मध्ये च हनीयसे च नमो वृषेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः वाच्याय च वाच्याय च नमः मृतराय च उत्तराय च नमस्तेभ्याय च तुल्याय च नमः श्रियाय च प्रेम्याय च नमः श्रियाय च प्राच्याय च नमः विभूषिताय च श्रियाय च नमः कवत्रिये च नमस्तये च नमः हिरण्याय च पुण्याय च नमो वृषाय च गोष्ठाय च नमः ेशाय च नमः धनञ्जाय च विवेकाय च नमः वाक्याय च कपलेशाय च नमः सुयाय च हर्याय च नमः पाकुसुयाय च सस्याय च नमो लोकयाय च लोकयाय च नमः उर्याय च सूर्याय च नमः वर्णाय च वर्णसदाय च नमः पूर्णमाय च विघ्नते च नमः आविघ्नते च प्रतिघ्नते च नमः विरोधर्षिशतो नमो नमो महाभिभ्यो देवानागुरुभ्यो नमो विष्णुभ्यो नमो विष्णुभ्यो नमः निरभिज्ञाद्रापे अन्धस्पदे नर्नलीलोलिला सम्प्रजानाम् एकां पशूनां माधे मारुन्मोचनः किञ्चन ममताय मातुराय तपसे भवतीरे शैलीराय प्रवरामहे प्रतिगिरि तथा समसुतिपदे चतुपदे विश्वांशुकं ग्रामे श्रीमनादुरं मार्जाय शिवातनुमो शिवाक्षाहावेकजि शिवाकृष्णेकजि दयालो मृगजि वसे पण्डो ेकाकुशासंयोजने वदन्वानि जन्मसि नीरग्रीवाः एकाकुशासंयोजने वदन्वानि जन्मसि नीरग्रीवाः श्रीकण्ठाः सर्वाचराः एकाकुशासंयोजने वदन्वानि जन्मसि जयविषेजराः एकाकुशासंयोजने वदन्वानि जन्मसि जे भूतानामधिपदयो विशिलासः एकाकुशत्रयोजने वदन्वानि जन्मसि क्षेमधामपक्षयुधायुधात्रयोजने वदन्वानि जन्मसि क्षेमधामपक्षयुधायुधात् एकाकुशत्रयोजने वदन्वानि जन्मसि क्षेत्रीर्थानि गम्भीरात् एकाकुशत्रयोजने वदन्वानि जन्मसि एकाकुशत्रयोजने वदन्वानि जन्मसि जयेदामन्तशभूयात् एकाकुशासंयोजने वदन्वानि जन्मसि नमोऽस्तुभ्यो ये दिव्येघाम्बरकमिकवः तेभ्यो तेभ्यो नमोऽस्तु वन्दुनो हृदयान्तुते चन्द्रिकोष्णो ज्येष्ठेभ्यो चेन्द्रिक्षेत्रेकवः तेभ्यो तेभ्यो नमोऽस्तु वन्दुनो हृदयान्तु ेभ्यो नमोऽस्तु वन्दुनो हृदयन्तु ते चन्द्रिकोष्णे कामन्तमेव प्रजावन्तः
कतिर्ब्रभागतागुते पशुः अपद्रमदीमश्यवदेवं ब्रह्मकम्मा जतानो प्रस्यस्कर्यतानः शेयस्कर्यतानो व्यवसाययात्ता भेकजमसि भेकजङ्गयेष्वाय मृगाय भेकजं मा सुखं मेकाय मे चैत्रं लकञ्जजामहे सुगन्धिं पुष्टिवर्धनं मा उदारतमिव बन्धनामिजो क्षीयमामृतस्तं ब्रह्मकञ्जजामहे सुगन्धिं पतिवेदनं मा उदारतमिव बन्धनामिजो क्षीयमामृतेन परो मूजवतो अवतदधर्मापिनाकावसा कृतिवासा अरिपुरुषन्नः शिवोभिरायुकञ्चमयेः कृष्णस्यायुकं वा देवेभ्यायुकं तन्नोऽस्त्रायुकं वा शिवो नामाश्रयस्तु मापाय क्रोधेनाय प्रजननाय राय स्तोकाय सुमयास्वाय सुवेजाय पञ्चविकोषदिशे सुपरिकोषदिशे सुपरिकोषदिशे नवविकोषदिशे
Shanti Deva Shanti.
Oh,